Ram Ram Ram. Namas Sarvebhyaha. We'll start the revision today with the first with the Dhyana Shloka. Then from 30th Shloka, we'll start the revision. Till 56, we'll do the revision. After that, I'll start teaching. Okay. Dhyana Shlokam by Sri Vidya Balakrishna. Can start. वाक्यामेव विभावयन् मनसि यः आदारविन्दं पुरः पश्यन्नारभते स्तुतिं सनियतं लब्ध्वा कटाक्षच्छविम् कामाक्ष्यां मृदुलस्मितां सुलहरीद्योत्स्नावयत्यान्विताम् आरोहत्यपवर्गसौधवलभीम् आनन्दवीचीमयीम्. I think you can raise your hands for the revision. Each one can tell 2 shlokas. 31, 30, 30, 30, 31, 32, 33, like that you have to proceed. Anybody wishing to tell the shloka, you can raise your hands first. Later, panelists can come. Namaste. कुतुकजुषिकाञ्चिदेशे कुमुदतपोराशिपाकशेखरिते कुरुते मनोविहारं कुलगिरिपरिबृढकुलैकमणिदीपे वीक्षेमहि काञ्चीपुरे विपुलस्तनकलश गरिमपरवशितं विद्रुमसहचरदेहं विभ्रमसमवायसारसन्नाहम् कुरुविन्दगोत्रगात्रं कूलचरं कमपि नैमिकम्पायाः कूलङ्कषकुचकुम्भं कुसुमायुधवीर्यसारसंरम्भम् कुड्मलितकुचकिशोरैः कुर्वाणैः काञ्चिदेशसौहार्दम् कुङ्कुमशोणैर्निचितम् कुशलपथं शम्भुसुकृतसम्भारैः अंकितकचेन केनचित् अन्धङ्करणौषधेन कमलानाम् अन्तःपुरेण शम्भोः अलङ्क्रिया कापि कल्प्यते काञ्च्याम् ऊरीकरोमि सन्ततम् ऊष्मलपालेन लालितं पुंसा उपकम्पमुचितखेलनम् उर्वीधरवंशसम्पदुन्मेषम्. Thank you, madam. अंकुरितस्तनकोरकम् अंकालङ्कारमेकचूतपतेः आलोके महिकोमलम् आगमसल्लापसारयाथाख्यम् पुञ्जितकरुणमुदञ्चितशिञ्जितमणिकाञ्चि किमपि काञ्चीपुरे मञ्जरितमृदुलहासम् पिञ्जरतनुरुचि पिनाकि मूलधनम् लोलहृदयोऽस्मि शम्भोः लोचनयुगलेन लेह्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायाम्. Okay, enough. Next participant. Srilata.
मधुकरसहचरचिकुरैः मदनागमसमयादीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्दैर्ममास्तु सारूप्यम् वदनारविन्दवक्षो वामाङ्कतटीवशं वदीभूता पुरुषा त्रितये त्रेधा पुरुषत्रितये पुरुषात्रितये नो पुरुषत्रितये पुरुषत्रितये त्रेधा पुरन्ध्रिरूपा त्वमेव कामाक्षी बाधाकरीं भवाब्देः आधाराद्यम्बुजेषु विचरन्तीम् आधारीकृतकाञ्चीं वीचिमेव विमृशामः कलयां यन्तः शशधर कलयाङ्कितमौलिम् अमलचिद्वलयाम् अलयाम् आगमपीठीनिलयां वलयाङ्कसुन्दरीम् अम्भाम्. Okay, good. Next participant. शर्वा परमसाधक कुर्बाणीताय कामपीतजुषे सर्वाकृतये शोणी मगर्वायास्मै समर्प्यते हृदयम् समयासान्त्यमयूखैः समया बुद्ध्या सदैव शीलितया उमया काञ्चीरतया न मया लभ्येत किं नु तादात्म्यम्. Okay. Your met has changed, but that is not a problem. Okay. Wherever you have to cut the words or cut the pada, that should be correct. Okay. So you have Okay, to okay. listen to the recording later. So next shloka, next participant. चन्दोस्तव पदपूजन सन्तोषरङ्कितस्य कामाक्षी बन्धो यदि भवति पुनः सिन्दूरं वस्तु बभ्रमीति शिला. Next. कुण्डलिकुमारि कुटिले चण्डिचराचर सवित्रिश्चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी. Okay, 46th shloka was right. 45th, you made some letters, mistakes and all. Okay, you have to go through it later. Okay, next participant, next shloka. अभिधाकृतिर्भिदाकृतिः अचिदाकृतिरपि चिदाकृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वम्. शिव Next shloka. शिव शिव पश्यन्ति समं श्रीकामाक्षी कटाक्षिता पुरुषाः विपिनं भव नम मित्रं लोष्टं च युवति बिम्बोष्टम्. Bimbostham Mahaprana, you should stress. Thank you. Okay, next shloka, next participant. कामपरिपन्थि कामिनि कामेश्वरि कामपीठमध्यगते कामधुघा भवकमले कामकले कामकोटिकामाक्षी मध्ये हृदयं मध्ये निटिलं मध्ये शिरोरपि वास्तव्यां चण्डकरशक्रकार्मुकचन्द्रसमाभां नमामि कामाक्षीम्. Okay, next participant, next shloka. Janaki Subramaniam. केलिलोलैः अखिलागमयन्त्रतन्त्रमन्त्रमयैः अतिशीतं मम मानसम् असमशरद्रोहि जीवनोपायैः
Next shloka. नन्दित मम हृदि काचन It is not Nandita, it is Nandati. नन्दति मम हृदि काचन मन्दिरयन्ति निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवयन्नादपरिणता तरुणी. Okay, next shloka, next participant. I think Lalita Muthuswamy is there. Yeah. You can tell. Okay. Can you hear me? I can hear you. This is the first time you are telling today, right? Yes. Start. Namaste. शम्पालदासवर्णं संवादयितुं भवत्वरचिकित्सां लिम्बामि मनसि किञ्चन सम्पादडरोहि सिद्धवैषज्ञम् अनुविदकुचकाठिन्याम् अधिवच्चक्रीडमङ्गजन्मविभोः आनन्ददां भजेताम् आनन्दब्रह्मतत्त्वबोधिसिराम्. Okay. ऐक्षिशिपाशाङ्कुशधरहस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्चिनिगमवाचां सिद्धान्तं शूलपाणिशुद्धान्तम् आहितविलासभङ्गीम् आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीमतुलाम् आद्यां विस्फूर्तिमाद्रिये विद्याम्. Srimate Namaha. Okay. Sharda, you can tell 55, 56 again. ऐशिशिपासाङ्कुशतरहस्तान्तं विस्मयार्हवृद्धान्तम् अधिकाञ्चीनिगमवाचसां सिद्धान्तं शूलपाणिशुद्धान्तम् आहितविलासपङ्कीम् आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीमतुलाम् आद्यां विस्फूर्तिम् आत्रिये विद्याम्. 55th shloka, you have to correct so many letters. You can hear the recording and correct it, okay? Okay. We'll move on to 57th shloka. Bharati, you can repeat the shloka. Mukopi Jatila Durgati Shokopi Mukopi Jatila Durgati Shokopi Smarati yaha Kshanam bhavatim Smarati yaha Kshanam bhavatim Mukopi Jatila Durgati Shokopi Smarati yaha Kshanam bhavatim Eko bhavati Sajantuhu
स जन्तुः एको भवति स जन्तुः एको भवति स जन्तुः एको भवति स जन्तुः लोकोत्तर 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 कीर्तिरेव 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 कामाक्षि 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 लोकोत्तरकीर्तिरेव कामाक्षि लोकोत्तरकीर्तिरेव कामाक्षि लोकोत्तरकीर्तिरेव कामाक्षि You can tell this shloka. मूकोऽपि जटिलदुर्गतिशोकोऽपि स्मरति यः क्षणं भवति एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षि. Okay, good. Sri Vidya, you can repeat the same shloka. कोऽपि जटिलदुर्गतिशोकोऽपि स्मरति यः क्षणं भवति एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षि. Okay, next shloka you can repeat. Sri Vidya. Panchadasha पञ्चदश पञ्चदश वर्णरूपं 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 पञ्चदश वर्णरूपं पञ्चदश वर्णरूपं पञ्चदश वर्णरूपं कञ्चन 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 काञ्चीविहार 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 धौरेयं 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 काञ्चीविहार धौरेयं काञ्चीविहार धौरेयं काञ्चीविहार धौरेयं कञ्चन कञ्चन पञ्चदश वर्णरूपं कञ्चन काञ्चीविहार धौरेयम् पञ्चदश वर्णरूपं कञ्चन काञ्चीविहार धौरेयम्. Repeat once more. पञ्चदश वर्णरूपं कञ्चन काञ्चीविहार धौरेयम्. पञ्चशरीयम् पञ्चशरीयं पञ्चशरीयं शम्भोः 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 पञ्चशरीयं शम्भोः पञ्चशरीयं शम्भोः पञ्चशरीयं शम्भोः वञ्चन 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 वैदग्ध्य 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 मूलम् मूलं मूलम् अवलम्बे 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 मूलमवलम्बे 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 वञ्चन वैदग्ध्य मूलमवलम्बे वञ्चन वैदग्ध्य मूलमवलम्बे वञ्चन वैदग्ध्य मूलमवलम्बे. Okay, you can tell the shloka now. Recite the shloka. पञ्चदश वर्णरूपं कञ्चन काञ्चीविहार धौरेयम्. पञ्चशरीयं शम्भोः
पञ्चन वैदग्ध्यमूलमवलम्बे Okay, repeat the shloka, Bharati. पञ्चदशवर्णरूपं कञ्चन काञ्चीविहारधौरेयं पञ्चशरीयं शम्भोः वञ्चनवैदग्ध्यमूलमवलम्बे. Okay, next shloka. परिणतिमतीम् परिणतिमतीं चतुर्धा परिणतिमतीं चतुर्धा पदवीं सुधियां समेत्य सौषुम्नीं पदवीं सुधियां समेत्य सौषुम्नीं पदवीं सुधियां समेत्य सौषुम्नीं पदवीं सुधियां समेत्य सौषुम्नीं पञ्चाशत् अर्णकल्पितम् पञ्चाशदर्णकल्पितम्. We'll tell this full, okay? Panchashadharnakalpitamadashilpam. It's not correct. पञ्चाशदर्णकल्पितमदशिल्पाम् त्वां नमामि कामाक्षी त्वां नमामि कामाक्षि पञ्चाशदर्णकल्पितमदशिल्पां त्वां नमामि कामाक्षी पञ्चाशदर्णकल्पितमदशिल्पां त्वां नमामि कामाक्षि. Okay, you can recite the shloka. परिणतिमतीं चतुर्धा पदवीं सुधियां समेत्य सौषुम्नीं पञ्चाशदर्णकल्पितमदशिल्पां त्वां नमामि कामाक्षि. Okay. You can recite the shloka, Sri Vidya. I think kalpitam, you should not separate there. Kalpitam adashilpa. Okay. परिणतिमतीं चतुर्धा पदवीं सुधियां समेत्य सौषुम्नीं पञ्चाशदर्णकल्पितपदशिल्पां स्वां नमामि कामाक्षि. Okay, next shloka. We'll move on to next shloka. Adikshanmama Gururat Adikshanmama Gururat आदिक्षान्त अक्षरात्मिकाम्
अक्षरात्मिकाम् विद्याम् विद्याम् आदिक्षान्ताक्षरात्मिकां विद्याम् आदिक्षान्ताक्षरात्मिकां विद्याम् आदिक्षान्ताक्षरात्मिकां विद्याम् स्वादिष्ठ स्वादिष्ठ चापदण्डाम् चापदण्डाम् स्वादिष्ठ चापदण्डाम् स्वादिष्ठचापदण्डाम् नेदिष्ठामेव नेदिष्ठामेव कामपीठगताम् कामपीठगताम् नेदिष्ठामेव कामपीठगताम् नेदिष्ठामेव कामपीठगताम् Recite this shloka. आदिक्षन्मम गुरुराट् आदिक्षान्ताक्षरात्मिकां विद्याम् स्वादिष्ठचापदण्डाम् नेदिष्ठामेव कामपीठगताम्. Good. Repeat this shloka, Bharati. आदिक्षन्मम गुरुराट् आदिक्षान्ताक्षरात्मिकां विद्याम् स्वादिष्ठचापदण्डाम् नेदिष्ठामेव कामपीठगताम्. We'll move on to the next shloka. 61. Tushyami तुष्यामि तुष्यामि Harshita हर्षित हर्षित Smara स्मर स्मर Shasanaya शासनया शासनया Tushyami Harshita Smara Shasanaya तुष्यामि हर्षितस्मर शासनया तुष्यामि हर्षितस्मर शासनया Kanchipura काञ्चीपुर काञ्चीपुर Kritasanaya कृतासनया कृतासनया Kanchipura Kritasanaya काञ्चीपुर कृतासनया काञ्चीपुर कृतासनया Swasanaya स्वासनया स्वासनया Sakala Jagat सकल जगत सकल जगत Bhasanaya भासनया भासनया Swasanaya Sakala Jagat Bhasanaya स्वासनया सकल जगद्भासनया स्वासनया सकल जगद्भासनया Kalita Shambara कलितशम्बर कलितशम्बर Asanaya आसनया आसनया Kalita Shambarasanaya कलितशम्बरासनया कलितशम्बरासनया Recite this shloka. तुष्यामि हर्षितस्मरशासनया काञ्चीपुरकृतासनया
स्वासनया सकलजगद्भासनया कलितशम्बरासनया. Repeat the shloka, Srividya. तुष्यामि हर्षितस्मरशासनया काञ्चीपुरकृतासनया स्वासनया सकलजगद्भासनया कलितशम्बरासनया. Okay, good. Next shloka. We'll move on to next shloka. Premavati. प्रेमवती प्रेमवती Kampayam. कम्पायां कम्पायां Themavati. स्थेमवती स्थेमवती Yatimanassu. यतिमनस्सु यतिमनस्सु Bhumavati. भूमवती भूमवती Premavati kampayam. प्रेमवती कम्पायां प्रेमवती कम्पायां Themavati yatimanassu bhumavati. स्थेमवती यतिमनस्सु भूमवती स्थेमवती यतिमनस्सु भूमवती Samavati. सामवती सामवती Nityagira. नित्यगिरा नित्यगिरा Samavati Nityagira. सामवती नित्यगिरा सामवती नित्यगिरा Somavati. सोमवती सोमवती Shirasi bhati. शिरसि भाति शिरसि भाति Haimavati. हैमवती हैमवती Somavati Shirasi bhati Haimavati. सोमवती शिरसि भाति हैमवती. Repeat once more. सोमवती शिरसि भाति हैमवती. Okay, recite the shloka. प्रेमवती कम्पायां स्थेमवती यतिमनस्सु भूमवती सामवती नित्यगिरा सोमवती शिरसि भाति हैमवती. Good. Next, Samhita. Can you repeat the shloka? प्रेमवती कम्पायां स्थेमवती यतिमनस्सु भूमवती सामवती नित्यगिरा सोमवती शिरसि भाति हैमवती. Okay, you can repeat Samhita. Next shloka. 63. Kautukina. कौतुकिना कौतुकिना Kampayam. कम्पायां कम्पायां Kautukina kampayam. कौतुकिना कम्पायां कौतुकिना कम्पायां Kausuma. कौसुम कौसुम Chapena. चापेन चापेन Kausuma chapena. कौसुम चापेन कौसुम चापेन Ilitenantaha. कीलितेनान्तः कीलितेनान्तः Kausuma chapena.
कौसुमचापेन कीलितेनान्तः कौसुमचापेन कीलितेनान्तः कौसुमचापेन कीलितेनान्तः कुलदैवतेन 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 महता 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 कुलदैवतेन महता कुलदैवतेन महता कुलदैवतेन महता कुड्मल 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 मुद्रां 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 कुड्मलमुद्रां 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 धुनोतु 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 नः प्रतिभा नः प्रतिभा नः प्रतिभा धुनोतु नः प्रतिभा धुनोतु नः प्रतिभा धुनोतु नः प्रतिभा कुड्मलमुद्रां धुनोतु नः प्रतिभा कुड्मलमुद्रां धुनोतु नः प्रतिभा कुड्मलमुद्रां धुनोतु नः प्रतिभा कौतुकिनाकम्पायां कौसुमचापेन कीलितेनान्तः कुलदैवतेन महता कुड्मलमुद्रां धुनोतु नः प्रतिभा Bharati, you can repeat this shloka. कौतुकिनाकम्पायां कौसुमचापेन कीलितेनान्तः कुलदैवतेन महता कुड्मलमुद्रां धुनोतु नः प्रतिभा 64th shloka, Bharati can repeat. यूनाकेनापि यूनाकेनापि मिलद्देहा मिलद्देहा यूनाकेनापि मिलद्देहा यूनाकेनापि मिलद्देहा यूनाकेनापि मिलद्देहा स्वाहा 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 सहाय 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 तिलकेन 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 स्वाहा सहाय तिलकेन स्वाहा सहाय तिलकेन स्वाहा सहाय तिलकेन सहकार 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 मूलदेशे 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 सहकार मूलदेशे सहकार मूलदेशे सहकार मूलदेशे संविद्रूपा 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 कुटुम्बिनी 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 रमते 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 संविद्रूपा कुटुम्बिनी रमते संविद्रूपा कुटुम्बिनी रमते संविद्रूपा कुटुम्बिनी रमते Recite this shloka. यूनाकेनापि
मिलद्देह स्वाहा सहायतिलकेन सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते. Next shloka. Repeat this shloka, Sri Vidya. यूनाकेनपि मिलद्देह Repeat the first pada. केनापि मिलद्देह स्वाहा सहायतिलकेन सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते. Next shloka you can repeat now. 65. Kusumashara Garva Sampat Kusumashara Garva Sampat Koshagriham Kusumashara Garva Sampat Koshagriham Bhati Kanchidesha Gatam Bhati Kanchidesha Gatam Sthapitam Asmin Kathamapi Sthapitam Asmin Kathamapi Gopitam Antarmaya Gopitam Antarmaya Manoratnam Gopitam Antarmaya Manoratnam Recite this shloka. कुसुमशरगर्वसम्पत्कोशगृहं भाति काञ्चिदेशगतं स्थापितमस्मिन् कथमपि गोपितमन्तर्मया मनोरत्नम्. Repeat this shloka, Samhita. कुसुमशरगर्वसम्पत्कोशगृहं भाति काञ्चिदेशगतं स्थापितमस्मिन् कथमपि गोपितमन्तर्मया मनोरत्नम्. Next shloka you can repeat, Samhita. Dagdha Shadadhva Aranyam Dagdha
दग्धषडध्वारण्यम् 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 दरदलित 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 कुसुम्भ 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 संभृत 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 आरुण्यम् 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 संभृतारुण्यम् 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 कुसुम्भ संभृतारुण्यम् कुसुम्भ संभृतारुण्यम् कुसुम्भ संभृतारुण्यम् दरदलित कुसुम्भ संभृतारुण्यम् दरदलित कुसुम्भ संभृतारुण्यम् दरदलित कुसुम्भ संभृतारुण्यम् कलये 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 नवतारुण्यम् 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 कम्पातटसीम्नि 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 किमपि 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 कारुण्यम् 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 कलये नवतारुण्यम् कलये नवतारुण्यम् कलये नवतारुण्यम् कम्पातटसीम्नि किमपि कारुण्यम् कम्पातटसीम्नि किमपि कारुण्यम् कम्पातटसीम्नि किमपि कारुण्यम् Recite the shloka. दशरध्वारण्यम् दरदलितकुसुम्भसंभृतारुण्यम् कलये नवतारुण्यम् कम्पातटसीम्नि किमपि कारुण्यम्. Okay. Now, whatever we have taught today, all the 10 shlokas will be recited by first 3 shlokas by Sri Vidya, next 3 shlokas by Bharati, last 4 shlokas by Samhita. Okay, start. कोऽपि जटिलदुर्गतिशो कोऽपि स्मरति यः क्षणं भवति एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षि पञ्चदशवर्णरूपम् कञ्चन काञ्ची विहारधौरेयम् पञ्चशरीयं शम्भोः वञ्चन वैदग्ध्यमूलमवलम्बे परिणतिमतीं चतुर्धा पदवीं सुधियां समेत्य सौषुम्नीं पञ्चाशदत्नकल्पितमदशिल्पां त्वां नमामि कामाक्षि. Good. Next, Bharati. आदिक्षन् मम आदिक्षान्ताक्षरात्मिकां विद्यां स्वादिष्ठचापदण्डां नेदिष्ठामेव कामपीठगताम् तुष्यामि हर्षितस्मरशासनया काञ्चीपुरकृतासनया स्वासनया सकलजगद्भासनया कलितशम्बरासनया
Next. प्रेमवती कम्पायां स्थेमवती यति मनस्सु भूमवती सामवती नित्यगिरा सोमवती शिरसि भाति हैमवती. Okay, good. कौतुकिना कम्पायां कौसुमचापेन कीलितेनान्तः कुलदैवतेन महता कुड्मलमुद्रान्धुनोतु नः प्रतिभा. यूनाकेनापि मिलद्देहा स्वाहा सहायतिलकेन सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते. कुसुमशरगर्वसम्पत्कोशगृहं भाति काञ्चिदेशगतं स्थापितमस्मिन् कथमपि गोपितमन्तर्मया मनोरत्नम्. दग्धषडध्वारण्यं दरदलितकुसुम्भसंभृतान्यं कलयेनवतारुण्यं कम्पातटसीम्नि किमपि कारुण्यम्. Okay. Now I think we can end today's class. 10 shlokas I have taught you today. Hopefully, last class we missed, so we'll make up with the other classes. Okay? Any doubts or anybody related to this? Anybody wants to ask anything? Means you can ask. Aishwarya, I think we can end the class. No questions, I suppose. All of you, please do practice all the shlokas, whatever we have taught, for the next class revision. If you have time, we'll revise all the shlokas next class. Okay? We'll make up like each one. We want to give you all the participants to recite, to give the chance, but the time restriction and shlokas also, we are having only 66. So many people raising hands. So we'll see next class. We'll revise and again we'll start the class next week. Okay? Ram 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 Sarvebhyaha Shri Gurubhyo Namaha. Punarmilamaha.